धारयामि ओम गौरी विभाजसलिलानि गच्छति एकपदे द्विपदे चतुष्पदे अष्टापदे नवपदे बभूषे सहस्राक्षरमणेभ्यो मन्ये यो वेदादोस्तरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरस्य परस्य महेश्वरः शारदा परमेश्वर्यै नमः वेदोक्तमन्त्रपुष्पं समर्पयामि कामलेकामिनां नित्यं कान्ते सर्वमनोहरे सरस्वती सदा भक्त्या ते करोमि प्रदक्षिणं नमो नमो जगन्मात्रे जगद्वन्दे नमो नमः जगदाद्ये नमस्तुभ्यं जगन्मातर्नमोऽस्तु ते शारदा परमेश्वर्यै नमः प्रदक्षिणनमस्कारान् समर्पयामि प्रसन्नार्घ्यं करिष्ये कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् प्रार्थनां करिष्ये अन्वहं कृपया देवी परमेशि प्रसीद मे अभीष्टदानात् देवेशि चतुराननवल्लभे विद्यां देहि धनं देहि यशो देहि शुभां मतिं देहि लक्ष्मीं शुभां मातः सुप्रसन्ना च भारती शारदा परमेश्वर्यै नमः महारथां प्रार्थयामि अनया पूजया श्री शारदा परमेश्वरी प्रीयताम्